श्रीगुरुभ्यो नमः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। रहस्यत्रयम् अथ प्राधानिकरहस्यम्। अस्य श्री सप्तशती रहस्यत्रयस्य अस्य श्री सप्तशती रहस्यत्रयस्य अस्य श्री सप्तशती रहस्यत्रयस्य ब्रह्म विष्णु रुद्राः ऋषयः ब्रह्म विष्णु रुद्राः ऋषयः ब्रह्म विष्णु रुद्राः ऋषयः श्री महाकाली महालक्ष्मी महासरस्वत्यः देवताः श्री महाकाली महालक्ष्मी महासरस्वत्यः देवताः श्री महाकाली महालक्ष्मी महासरस्वत्यः देवताः। अनुष्टुप् छन्दः अनुष्टुप् छन्दः अनुष्टुप् छन्दः नवदुर्गा महालक्ष्मीर्बीजम् नवदुर्गा महालक्ष्मीर्बीजम् नवदुर्गा महालक्ष्मीर्बीजम् श्रीं शक्तिः श्रीं शक्तिः श्रीं शक्तिः मम अभीष्टफलसिद्धये मम अभीष्टफलसिद्धये मम अभीष्टफलसिद्धये श्री जगदम्बा प्रीत्यर्थे श्री जगदम्बा प्रीत्यर्थे श्री जगदम्बा प्रीत्यर्थे सप्तशती पाठान्ते जपे विनियोगः सप्तशती पाठान्ते जपे विनियोगः सप्तशती पाठान्ते जपे विनियोगः। राजोवाच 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 भगवन्नवतारामे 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 चण्डिकायास्त्वयोदिताः चण्डिकायास्त्वयोतिदाः चण्डिकायास्त्वयोतिदाः एतेषां प्रकृतिं ब्रह्मन् एतेषां प्रकृतिं ब्रह्मन् एतेषां प्रकृतिं ब्रह्मन् प्रधानं वक्तुमर्हसि प्रधानं वक्तुमर्हसि प्रधानं वक्तुमर्हसि भगवन्नवतारामे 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 चण्डिकायास्त्वयोदिताः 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 एतेषां प्रकृतिं ब्रह्मन् एतेषां प्रकृतिं ब्रह्मन् एतेषां प्रकृतिं ब्रह्मन् प्रधानं वक्तुमर्हसि प्रधानं वक्तुमर्हसि प्रधानं वक्तुमर्हसि भगवन्नवतारामे चण्डिकायास्त्वयोदिताः भगवन्नवतारामे चण्डिकायास्त्वयोदिताः भगवन्नवतारामे चण्डिकायास्त्वयोदिताः एतेषां प्रकृतिं ब्रह्मन् प्रधानं वक्तुमर्हसि एतेषां प्रकृतिं ब्रह्मन् प्रधानं वक्तुमर्हसि। एतेषां प्रकृतिं ब्रह्मन् प्रधानं वक्तुमर्हसि। भगवन्नवतारा मे चण्डिकायास्त्वयोदिताः। भगवन्नवतारा मे चण्डिकायास्त्वयोदिताः। भगवन्नवतारा मे चण्डिकायास्त्वयोदिताः। एतेषां प्रकृतिं ब्रह्मन् प्रधानं वक्तुमर्हसि। एतेषां प्रकृतिं ब्रह्मन् प्रधानं वक्तुमर्हसि। एतेषां प्रकृतिं ब्रह्मन् प्रधानं वक्तुमर्हसि। भगवन्नवतारा मे चण्डिकायास्त्वयोदिताः। एतेषां प्रकृतिं ब्रह्मन् प्रधानं वक्तुमर्हसि। भगवन्नवतारा मे चण्डिकायास्त्वयोदिताः। एतेषां प्रकृतिं ब्रह्मन् प्रधानं वक्तुमर्हसि। भगवन्नवतारा मे चण्डिकायास्त्वयोदिताः। एतेषां प्रकृतिं ब्रह्मन् प्रधानं वक्तुमर्हसि। आराध्यं यन्मया देव्याः। आराध्यं यन्मया देव्याः। आराध्यं यन्मया देव्याः। स्वरूपं येन वै द्विज। स्वरूपं येन वै द्विज। स्वरूपं येन वै द्विज। विधिना ब्रूहि सकलम्। विधिना ब्रूहि सकलम्। विधिना ब्रूहि सकलम्। यथावत् प्रणतस्य मे। यथावत् प्रणतस्य मे। यथावत् प्रणतस्य मे। आराध्यं यन्मया देव्याः। आराध्यं यन्मया देव्याः। आराध्यं यन्मया देव्याः। स्वरूपं येन वै द्विज। स्वरूपं येन वै द्विज। स्वरूपं येन वै द्विज। विधिना ब्रूहि सकलम्। विधिना ब्रूहि सकलम्। विधिना ब्रूहि सकलम्। यथावत् प्रणतस्य मे। यथावत् प्रणतस्य मे। यथावत् प्रणतस्य मे। आराध्यं यन्मया देव्या स्वरूपं येन वै द्विज। आराध्यं यन्मया देव्या स्वरूपं येन वै द्विज। आराध्यं यन्मया देव्या स्वरूपं येन वै द्विज। विधिना ब्रूहि सकलं यथावत् प्रणतस्य मे। विधिना ब्रूहि सकलं यथावत् प्रणतस्य मे। विधिना ब्रूहि सकलं यथावत् प्रणतस्य मे। आराध्यं यन्मया देव्या स्वरूपं येन वै द्विज। आराध्यं यन्मया देव्या स्वरूपं येन वै द्विज। आराध्यं यन्मया देव्या स्वरूपं येन वै द्विज। विधिना ब्रूहि सकलं यथावत् प्रणतस्य मे। विधिना ब्रूहि सकलं यथावत् प्रणतस्य मे। विधिना ब्रूहि सकलं यथावत् प्रणतस्य मे। आराध्यं यन्मया देव्या स्वरूपं येन वै द्विज। विधिना ब्रूहि सकलं यथावत् प्रणतस्य मे। आराध्यं यन्मया देव्या स्वरूपं येन वै द्विज। विधिना ब्रूहि सकलं यथावत् प्रणतस्य मे। आराध्यं यन्मया देव्या स्वरूपं येन वै द्विज। विधिना ब्रूहि सकलं यथावत् प्रणतस्य मे। ऋषिरुवाच। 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 इदं रहस्यं परमम्। इदं रहस्यं परमम्। इदं रहस्यं परमम्। अनाख्येयं प्रचक्ष्यते। अनाख्येयं प्रचक्षते। अनाख्येयं प्रचक्षते। भक्तोऽसीति न मे किञ्चित्। भक्तोऽसीति न मे किञ्चित्। भक्तोऽसीति न मे किञ्चित्। तवावाच्यं नराधिप। तवावाच्यं नराधिप। तवावाच्यं नराधिप। इदं रहस्यं परमम्। इदं रहस्यं परमम्। इदं रहस्यं परमम्। अनाख्येयं प्रचक्ष्यते। अनाख्येयं प्रचक्षते। अनाख्येयं प्रचक्षते। भक्तोऽसीति न मे किञ्चित्। भक्तोऽसीति न मे किञ्चित्। भक्तोऽसीति न मे किञ्चित्। तवावाच्यं नराधिप। तवावाच्यं नराधिप। तवावाच्यं नराधिप। इदं रहस्यं परममनाख्येयं प्रचक्ष्यते। इदं रहस्यं परममनाख्येयं प्रचक्षते। इदं रहस्यं प्रचक्ष्यते। इदं रहस्यं परममनाख्येयं प्रचक्ष्यते। भक्तोऽसीति न मे किञ्चित् तवावाच्यं नराधिप। भक्तोऽसीति न मे किञ्चित् तवावाच्यं नराधिप। भक्तोऽसीति न मे किञ्चित् तवावाच्यं नराधिप। इदं रहस्यं परममनाख्येयं प्रचक्ष्यते। इदं रहस्यं परममनाख्येयं प्रचक्ष्यते। इदं रहस्यं परममनाख्येयं प्रचक्ष्यते। भक्तोऽसीति न मे किञ्चित् तवावाच्यं नराधिप। भक्तोऽसीति न मे किञ्चित् तवावाच्यं नराधिप। भक्तोऽसीति न मे किञ्चित् तवावाच्यं नराधिप। इदं रहस्यं परमम् अनाख्येयं प्रचक्ष्यते। भक्तोऽसीति न मे किञ्चित् तवावाच्यं नराधिप। इदं रहस्यं परममनाख्येयं प्रचक्ष्यते। भक्तोऽसीति न मे किञ्चित् तवावाच्यं नराधिप। इदं रहस्यं परममनाख्येयं प्रचक्ष्यते। भक्तोऽसीति न मे किञ्चित् तवावाच्यं नराधिप। सर्वस्याद्या महालक्ष्मीः। सर्वस्याद्या महालक्ष्मीः। सर्वस्याद्या महालक्ष्मीः। त्रिगुणा परमेश्वरी। त्रिगुणा परमेश्वरी। त्रिगुणा परमेश्वरी। लक्ष्या लक्ष्यस्वरूपा सा। लक्ष्या लक्ष्यस्वरूपा सा। लक्ष्या लक्ष्यस्वरूपा सा। व्याप्य कृत्स्नं व्यवस्थिता। व्याप्य कृत्स्नं व्यवस्थिता। व्याप्य कृत्स्नं व्यवस्थिता। सर्वस्याद्या महालक्ष्मीः। सर्वस्याद्या महालक्ष्मीः। सर्वस्याद्या महालक्ष्मीः। त्रिगुणा परमेश्वरी। त्रिगुणा परमेश्वरी त्रिगुणा परमेश्वरी। लक्ष्या लक्ष्यस्वरूपा सा। लक्ष्या लक्ष्यस्वरूपा सा। लक्ष्या लक्ष्यस्वरूपा सा। व्याप्य कृत्स्नं व्यवस्थिता। व्याप्य कृत्स्नं व्यवस्थिता। व्याप्य कृत्स्नं व्यवस्थिता। सर्वस्याद्या महालक्ष्मीस्त्रिगुणा परमेश्वरी। सर्वस्याद्या महालक्ष्मीस्त्रिगुणा परमेश्वरी। सर्वस्याद्या महालक्ष्मीस्त्रिगुणा परमेश्वरी। लक्ष्या लक्ष्यस्वरूपा सा व्याप्य कृत्स्नं व्यवस्थिता। लक्ष्या लक्ष्यस्वरूपा सा व्याप्य कृत्स्नं व्यवस्थिता। लक्ष्या लक्ष्यस्वरूपा सा व्याप्य कृत्स्नं व्यवस्थिता। सर्वस्याद्या महालक्ष्मीस्त्रिगुणा परमेश्वरी। सर्वस्याद्या महालक्ष्मीस्त्रिगुणा परमेश्वरी। सर्वस्याद्या महालक्ष्मीस्त्रिगुणा परमेश्वरी। लक्ष्या लक्ष्यस्वरूपा सा व्याप्य कृत्स्नं व्यवस्थिता। लक्ष्या लक्ष्यस्वरूपा सा व्याप्य कृत्स्नं व्यवस्थिता। लक्ष्या लक्ष्यस्वरूपा सा व्याप्य कृत्स्नं व्यवस्थिता। सर्वस्याद्या महालक्ष्मीस्त्रिगुणा परमेश्वरी। लक्ष्या लक्ष्यस्वरूपा सा व्याप्य कृत्स्नं व्यवस्थिता। सर्वस्याद्या महालक्ष्मीस्त्रिगुणा परमेश्वरी। लक्ष्या लक्ष्यस्वरूपा सा व्याप्य कृत्स्नं व्यवस्थिता। सर्वस्याद्या महालक्ष्मीस्त्रिगुणा परमेश्वरी। लक्ष्या लक्ष्यस्वरूपा सा व्याप्य कृत्स्नं व्यवस्थिता। मातुलिङ्गं गदां खेटं। मातुलिङ्गं गदां खेटं। मातुलिङ्गं गदां खेटं। पानपात्रं च बिभ्रति। पानपात्रं च बिभ्रति। पानपात्रं च बिभ्रति। नागं लिङ्गं च योनिं च। नागं लिङ्गं च योनिं च। नागं लिङ्गं च योनिं च। बिभ्रति नृपमूर्धनि। बिभ्रति नृपमूर्धनि। बिभ्रति नृपमूर्धनि। मातुलिङ्गं गदां खेटं। मातुलिङ्गं गदां खेटं। मातुलिङ्गं गदां खेटं। पानपात्रं च बिभ्रति। पानपात्रं च बिभ्रति। पानपात्रं च बिभ्रति। नागं लिङ्गं च योनिं च। नागं लिङ्गं च योनिं च। नागं लिङ्गं च योनिं च। बिभ्रति नृपमूर्धनि। बिभ्रति नृपमूर्धनि। बिभ्रति नृपमूर्धनि। मातुलिङ्गं गदां खेटं पानपात्रं च बिभ्रति। मातुलिङ्गं गदां खेटं पानपात्रं च बिभ्रति। मातुलिङ्गं गदां खेटं पानपात्रं च बिभ्रति। नागं लिङ्गं च योनिं च बिभ्रति नृपमूर्धनि। नागं लिङ्गं च योनिं च बिभ्रति नृपमूर्धनि। नागं लिङ्गं च योनिं च बिभ्रति नृपमूर्धनि। मातुलिङ्गं गदां खेटं पानपात्रं च बिभ्रति। मातुलिङ्गं गदां केटं बाणपात्रं च बिभ्रति। मातुलिङ्गं गदां केटं बाणपात्रं च बिभ्रति। नागं लिङ्गं च योनिं च बिभ्रति नृपमूर्धनि। नागं लिङ्गं च योनिं च बिभ्रति नृपमूर्धनि। नागं लिङ्गं च योनिं च बिभ्रति नृपमूर्धनि। मातुलिङ्गं गदां खेटं पानपात्रं च बिभ्रति। नागं लिङ्गं च योनिं च बिभ्रति नृपमूर्धनि। मातुलिङ्गं गदां केटं बाणपात्रं च बिभ्रति। नाकं लिङ्गं च योनिं च बिभ्रति नृपमूर्धनि। मातुलिङ्गं गदां केटं बाणपात्रं च बिभ्रति। नाकं लिङ्गं च योनिं च बिभ्रति नृपमूर्धनि। तप्त काञ्चन वर्णाभा। तप्त काञ्चन वर्णाभा। तप्त काञ्चन वर्णाभा। तप्त काञ्चन भूषणा। तप्त काञ्चन भूषणा। तप्त काञ्चन भूषणा। शून्यं तदखिलं स्वेन। शून्यं तदखिलं स्वेन। शून्यं तदखिलं स्वेन। पूरयामास तेजसा। पूरयामास तेजसा। पूरयामास तेजसा। तप्त काञ्चन वर्णाभा। तप्त काञ्चन वर्णाभा। तप्त काञ्चन वर्णाभा। तप्त काञ्चन भूषणा। तप्त काञ्चन भूषणा। तप्त काञ्चन भूषणा। शून्यं तदखिलं स्वेन। शून्यं तदखिलं स्वेन। शून्यं तदखिलं स्वेन। पूरयामास तेजसा। पूरयामास तेजसा। पूरयामास तेजसा। तप्त काञ्चन वर्णाभा। तप्त काञ्चन भूषणा। तप्त काञ्चन वर्णाभा। तप्त काञ्चन भूषणा। तप्त काञ्चन वर्णाभा। तप्त काञ्चन भूषणा। शून्यं तदखिलं स्वेन पूरयामास तेजसा। शून्यं तदखिलं स्वेन। शून्यं तदखिलं स्वेन पूरयामास तेजसा। शून्यं तदखिलं स्वेन पूरयामास तेजसा। तप्त काञ्चन वर्णाभा। तप्त काञ्चन भूषणा। तप्त काञ्चन वर्णाभा। तप्त काञ्चन भूषणा। तप्त काञ्चन वर्णाभा। तप्त काञ्चन भूषणा। शून्यं तदखिलं स्वेन पूरयामास तेजसा। शून्यं तदखिलं स्वेन पूरयामास तेजसा। शून्यं तदखिलं स्वेन पूरयामास तेजसा। तप्त काञ्चन वर्णाभा। तप्त काञ्चन भूषणा। शून्यं तदखिलं स्वेन पूरयामास तेजसा। तप्त काञ्चन वर्णाभा। तप्त काञ्चन भूषणा। शून्यं तदखिलं स्वेन पूरयामास तेजसा। तप्त काञ्चन वर्णाभा। तप्तकाञ्चनभूषणा शून्यं तदखिलं स्वेन पूरयामास तेजसा. இந்த ஸ்லோகங்களை சொல்லிடுறேன். ராஜோவாச்ச भगवन्नवतारामे चण्डिकायास्त्वयोदिताः एतेषां प्रकृतिं ब्रह्मन् प्रधानं वक्तुमर्हसि आराध्यं यन्मया देव्याः स्वरूपं येन वै द्विज विधिना ब्रूहि सकलं यथावत् प्रणतस्य मे. ऋषिरुवाच इदं रहस्यं परमम् अनाख्येयं प्रचक्ष्यते भक्तोऽसीति न मे किञ्चित् तवावाच्यं नराधिप सर्वस्याद्या महालक्ष्मीः त्रिगुणा परमेश्वरी लक्ष्या लक्ष्यस्वरूपा सा व्याप्य कृत्स्नं व्यवस्थिता मातुलिङ्गं गदां खेटं पानपात्रं च बिभ्रती नागं लिङ्गं च योनिं च बिभ्रती नृपमूर्धनि तप्त काञ्चन वर्णाभा तप्त काञ्चन भूषणा शून्यं तदखिलं स्वेन पूरयामास तेजसा वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युः तं नमामि गजाननं. गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः.